ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम। तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे विहितमना वनङ्गतोऽभूत्। पापोऽभिक्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यनन्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति। त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः। तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताग्गे परिमथितादथोरुदण्डात्। तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताङ्गे परिमथितादथोरुदण्डात्। दोर्दण्डे परिमथिते त्वमाविरासीः। विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैर्परिणुत भाविभूरिवीर्यः वेनार्त्या कबलिता सम्पदं धरित्री आक्रान्ता निजधनुषा समामकार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुजितचारुभाजनेषु अन्नादीर्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम्। आत्मानैयजति मखैस्त्वयि त्रिधामन् आरब्धे शतमवमाज्यि मेध। आत्मानैयजति मखैस्त्वयि त्रिधामन् आरब्धे शततममाजि वाजिमेधयागे स्पर्धालुशतमखयेत्यनीचवेषः धृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथास्त्वयं स्वम्। तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपदः कदापि देव। सस्त्रस्थं मुनिनिवकं हितानि शंसन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।